Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Srimad Bhagavad Gita. The Bhagavad Gita encourages us to live life with purity, strength, discipline, honesty, kindness, and integrity in order to find our purpose and to live it fully. 11th chapter Vishwarupa Darshana Yoga, that is, Yoga of the vision of the universal form. One who reads will get victory. Rupam Mahatte Bahu Vaktra Netram Maha Bhaho Bahu Bhahu Rupadam Bahudaram Bahudramstra Karalam Drishtva Lokaha Pravyatitas Tadaham. Rupam Mahatte Bahu Vaktra Netram Maha Bhaho Bahu Bhahu Rupadam Bahudaram Bahudramstra Karalam Drishtva Lokaha Pravyatitas Tadaham. Rupam Mahatte Bahuvaktra Netram Mahabhavo Bahubahurupadam Bahudaram Bahudramstra Karalam Drishtva Lokaha Pravyatithastadaham. Nabaha Sprusham Deepta Maneka Varnam Vyata Nanam Deepta Vishala Netram Dushtva Hi Tvam Pravyatitanta Ratma Dhrutim Na Vindami Shamam Cha Vishnu. Nabaha Sprusham Deepta Maneka Varnam Vyata Nanam Deepta Vishala Netram Dushtva Hi Tvam Pravyatitanta Ratma Dhrutim Na Vindami Shamam Cha Vishnu. Napasprusham Deeptamanekavarnam Vyatananam Deeptavishalanetram Dushtva hi Tvam Pravyatitantaratma Dhutim na vindami shamam cha Vishnu. Dramstra Karalani cha te Mukhani Drustvaiva Kalanala Sannibhani Disho na Jane na Labhe cha Sharma Prasida Devesha Jagannivasa. Dramstra Karalani cha te Mukhani Drustvaiva Kalanala Sannibhani Disho na Jane na Labhe cha Sharma Prasida Devesha Jagannivasa. Dramstra Karalani cha te Mukhani Drustvaiva Kalanala Sannibhani Disho na Jane na Labhe cha Sharma Prasida Devesha Jagannivasa. Ami cha Tvam Dhritarashtrasya
पुत्राः सर्वे सहैवावनि पालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तदासौ सहास्मदीयैरपि योद्धमुख्यैः अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनि पालसङ्गैः भीष्मो द्रोणः सूतपुत्रस्तदासौ सहास्मदीयैरपि योद्धमुख्यैः अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनि पालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तदासौ सहास्मदीयैरपि योद्धमुख्यैः वक्त्राणि त्वे त्वरमाना विशन्ति द्रंष्ट्रा करालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सदृश्यन्ते चूर्णितैरुत्तमाङ्गैः वक्त्राणि त्वे त्वरमाना विशन्ति द्रंष्ट्रा करालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सदृश्यन्ते चूर्णितैरुत्तमाङ्गैः वक्त्राणि ते त्वरमाना विशन्ति द्रंष्ट्रा करालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो अम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्रान्भिविज्वलन्ति यथा नदीनां बहवो अम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्रान्भिविज्वलन्ति यथा नदीनां बहवो अम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्रान्भिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नासाय समृद्धवेगाः तदैव नासाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगाः यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नासाय समृद्धवेगाः तदैव नासाय विशन्ति लोकास्तवापि
तवापि वक्त्राणि समृद्धवेगाः यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नासाय समृद्धवेगाः तदैव नासाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगाः लेलीह्यसे घ्रसमानः समन्ताल् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्त ओग्राः प्रतपन्ति विष्णो लेलीह्यसे घ्रसमानः समन्ताल् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्त ओग्राः प्रतपन्ति विष्णो लेलीह्यसे ग्रसमानसमन्ताल् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः श्रीभगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात्त्वमुत्तिष्ठ यशो लभस्व
जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् तस्मात्त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् तस्मात्त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्ग बिन्दु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.